कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं
करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो
विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं
नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च
मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कम्टि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कम्टि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कम्टि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कम्टि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कम्टि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कम्टि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कम्टि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कम्टि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कम्टि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं
ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं
सर्वाङ्गे हरिचन्दनं च कलयन् कम्टि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कम्टि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कम्टि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कम्टि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कम्टि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कम्टि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कम्टि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कम्टि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कम्टि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कम्टि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि।
कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कम्टि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कम्टि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कम्टि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कम्टि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कम्टि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कम्टि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कम्टि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कम्टि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कम्टि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं
सर्वाङ्गे हरिचन्दनं च कलयन् कम्टि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कम्टि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कम्टि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कम्टि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कम्टि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कम्टि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कम्टि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कम्टि च मुक्तावलिं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कम्टि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि।
कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं
करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कम्टि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कम्टि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कम्टि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कम्टि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कम्टि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कम्टि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कम्टि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कम्टि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कम्टि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कम्टि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो
विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं
नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कम्टि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कम्टि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कम्टि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कम्टि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कम्टि च मुक्तावलिं गोपस्त्रिपरिवेष्टितो विजयते गोपालचूडामणि कस्तूरीतिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कम्टि च मुक्तावलिं